शरण्य परमपरात्मा स एव सर्वं भुवनं सुसाक्षे स सर्वलोकस्य सुभासुपत्यानं वै ज्ञात्वा मृत्युमप्येतजन्तुर्नान्यपं तारकविमुक्तहेतुः सर्वेषु भूतेषु गणेशमेकं विघ्नायतं मृत्युमुखात् प्रमुच्यते स एव मास्ताय शरीरमेकं मायामयं मोहयते सर्वं सत्पत्योऽहं कुरुते कर्मकाले स एव कलमानि कलोति कारयन् एको गणेशो बहुधा सन्निविष्टस्य वैत्पूजितस्य मुखो हि भूत्वा तत्ते मनोभीष्टमनन्तसद्यस्य वैर्बलिर्बलिनामग्रगण्याः पुण्यस्य नमोऽन्तरायो न च कर्मलोपः न पुण्यपापे नमतिर्न यस्याय एवं विदित्वा गणनादत्वं निरन्तराय निजभोजभीजं क्षेमङ्करं सन्ततसोऽत्यहेतं प्रयातसिद्धं गणनादत्वं जमां विद्यां प्राप्य गौरीमहेशादभीष्टसिद्धं समवा आत्मसिद्धिः पूजापराधं जजापमन्त्रं शम्भुं पतिं प्राप्य मदं जपापात्य यमां हेरं भवति चितमिदेते सर्वान् कामान् लभते सर्वपापै प्रमुक्तो भवदुर्वैर्देवैज्ञातो भवदुर्वैर्देवैर्पूजितो भवदुर्ववेदवाराजनमन्यं लभते गणेशसायुज्यमां पाहि समन्तात् वाङ्मयस्त्वं चन्ममयस्त्वमानन्दमयस्त्वं ब्रह्ममयस्त्वं सच्चिदानन्दाद्वितीयो नित्यं प्रत्यक्षं ब्रह्मासत्वं ज्ञानमयो विज्ञानमयोऽसि सर्वं जगदं चिन्मयं तत्त्वो जायते सर्वं जगदं तत्त्वस्तिष्ठति सर्वं जगद्वैलैष्यदेतेतं भूमिरापो न लोभाजनवस्त्वं चत्वारि वाक्यानित्यं गुणत्रयातीतः त्वं देहत्रयातीतः त्वं कालत्रयातीतः त्वं मूलाधारे स्थितोऽसि नित्यं त्वं शक्तित्रयात्मकः त्वां योगिनोऽध्यायन्ति नित्यं तं ब्रह्मास्त्वं विष्णुस्त्वं रुद्रस्त्वम् इन्द्रस्त्वं सूर्यस्त्वं चन्द्रमास्त्वम् अग्निस्त्वं ब्रह्मा भूर्भुवश्चरं कणादि पूर्वमुच्चार्य वर्णाति तदनन्तरं वनश्वानमतः पश्चात् रूपं बिन्दमुत्तमं नागस्सन्धानं संहिता सन्देहे श्रैषा गणेश विद्याकनकर्षिः नृत्यति गायत्रीश्चन्दः गणपतिर्देवता एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात् एकदन्तं चतुरहस्तं पाशमं कुशधारणं गदां च वरदं हस्तं बिभ्राणं मूषकध्वजं रक्तं लम्बोदरं सोत्पकर्णं रक्तं च वाचतं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैश्च पूजितं भक्तानुकम्पनं देवं जगत्कारणमुच्यतम् आविर्भूतं च सृष्ट्याधोत् प्रकृतेत् पुरुषात् परं देवं ध्यायते यो नित्यं स योगी योगिनां वरः वो नमो व्रातपतये नमो गणपतये नमो वो नमः प्रथमपतये नमस्ते स्थलम्बोदराय एकदन्ताय विघ्नविनाशनाय सुप्रसदाय वरदमूर्तये नमो नमः ये दर्वनशीर्षमदेते सद्ब्रह्मा भूयाय कल्पिते स सर्वसुखमेतते सर्वबाधकात् प्रमुच्यते प्रातरधीयानो दिवसकृतं पापन्नाशयते सायं प्रातःप्रयञ्जान पाप अपाप भवते जयते सवाञ्छितमवाप्नोते यः साध्यः समिद्भिर्यजते सर्वान् कामान् लभते ॐ भद्रं कर्णेभिश्रुनयामदेवाः भद्रं पश्येमाक्षभिर्यजित्राः त्रिरङ्गे स्तुष्टुवागुंसस्तनोभिः व्यसेम देवहितं जतायुः स्वस्ति न इन्द्रोऽब्धश्रवाः स्वस्ति नः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नः बृहस्पतिर्धातु ॐ शां दिश्यां तिः ॐ नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमः विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः महद्भयाक्षल्लकेभ्यश्च वो नमो नमः रतिभ्यो रतेभ्यश्च वो नमो नमो रतेभ्यः रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रुभ्यः सङ्ग्रहीतृभ्यश्च वो नमो नमस्तक्षुभ्यो रतकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुंजिष्टेभ्यो निषादेभ्यश्च वो नमो नमः शुकृभ्यो तन्वकृभ्यश्च वो नमो नमः विष्टाजित नमः मेढिष्टमाजितेषमदे नमः ह्रस्वाजित वामनाजित नमः बृहदे च वर्षीयसे नमः वृद्धाजित संवृद्धने नमः क्रियाजित प्रथमाजित नमः आसवेशाजित सीभ्याजित नमः ऊर्म्याजितावस्पुन्याजित नमस्र तस्याजित द्वीप्याजित नमः ज्येष्ठाजित कनिष्ठाजित नमः पूर्वजाय चापरजाजित नमः मध्यमाजितापगल्भाजित नमः च कन्याजित बुद्धिजाजित नमः सोभ्याजित प्रतिसर्याजित नमः याम्याजित क्षेम्याजित नमः वर्वर्याजित कल्याजित नमः श्लोक्याय चावसान्याजित नमः वन्याजित कक्ष्याजित नमः स्रवाजित प्रतिस्रवाजित नमः आशिष्यनाय चासुरदाजित नमः सूराय चापविन्दते नमः ब्रह्मणे च परबुधने नमः भिरमणे च कवचने नमः श्रोताय च श्रुतसेनाजित नमः दुन्दुभ्याय चाहनन्याय नमः धृष्णवे च प्रमृषाय नमः धोताय च प्रहिताय नमः शङ्कने शेषधमदे नमस्तीक्ष्णे च वेचायुधने च नमः स्वायुधाय नमने च नमः स्तृत्याय पत्याय नमः कात्याय नीप्याय नमः सूद्याय सारस्याय च नमो नाद्याय च वैशन्ताय नमः कूप्याय च वट्याय नमः वृष्याय च नमः मेघीयाय च विद्युत्याय नमः यिध्रयाय च तप्याय नमः वात्याय च रेश्म्याय नमः वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शङ्घाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयसे नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्त्याय च कूल्याय च नमः पार्याय च
वार्याज नमः प्रतरणाज दोत्तरणाज नमादार्याज लाभ्याज नमस्तष्प्याज फेन्याज नमस्य गत्याज प्रवाह्याज नमैरण्याज प्रपत्याज नमः किकुंसलाज दक्षयणाज नमः कवर्धनाज बलस्तयाज नमः गोष्ठ्याज कृत्याज नमस्तल्प्याज गेह्याज नमः काट्याज कफरे